देवो भगवान् देवकीसुतः ॐ नमो भगवते वासुदेवाय ॐ विश्वाय नमः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञो क्षर एव च योगो योगविदान्यता प्रधानपुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्ताणुर्भूतादिर्निद्रव्यः सम्भवो भावनो भर्ता प्रभुरीश्वरः स्वयं भूषम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो उमरप्रभुः विश्वकर्मा मनुस्पष्टः स्तविष्ठस्तविरो ध्रुवः अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिगुधाम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्याधः प्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्धि सर्वादरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिस्मृतः वसुर्वसुमना सत्या समात्मा संमितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयो निशुचिश्रवाः अमृतशाश्वतस्ताणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्षकृतागतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः बृहाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः न भो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघ शुचिरोर्जितः